श्रीमङ्गलचण्डिकास्तोत्रम् ध्यानम् देवीम् षोडशवर्षीयाम् रम्याम् सुस्थिरयौवनाम् सर्वरूपगुणाढ्याम् च कोमलाङ्गीम् मनोहराम् श्वेतचम्पकवर्णाभाम् चन्द्रकोटिसमप्रभाम् वह्निशुद्धांशुकाधानाम् रत्नभूषणभूषिताम् िभ्रतीम् कबरीभारम् मल्लिकामाल्यभूषितम् बिम्भोष्ठिम् सुदतीम् शुद्धाम् शरत्पद्मनि भाननाम् ईषद्धास्यप्रसन्नास्याम् सुनीलोत्पललोचनाम् जगद्धात्रीम् च धात्रीम् च सर्वेभ्यः सर्वसम्पदाम् संसारसागरे घोरे पोतरूपाम् वराम् भजे देव्याश्चध्यानमित्येवम् ध्यानमित्येवम् स्थवनम् श्रूयताम् मुने प्रयतः सङ्कटग्रस्तो येन शंकर उवाच रक्ष रक्ष जगन्मातः हा, देवीमङ्गलचण्डिके हारिके विपदाम् राशे हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलदायिके शुभे मङ्गलदक्षे च शुभे मङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले सताम् मङ्गलप्रदे देवि सर्वेषाम् मङ्गलालये पूज्ये मङ्गलवारे च मङ्गलाभीष्टदेवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततम् मङ्गलाधिष्ठात्री च देवी मङ्गलानाम् मङ्गले संसारमङ्गलाधारे मोक्षमङ्गलदायिनी सारे च मङ्गलाधारे पारे च सर्वकर्मणाम् प्रतिमङ्गलवारे च पूज्ये दुर्गे सुखप्रदे स्तोत्रेणानेन शम्भुश्च स्तुत्वा मङ्गलचण्डिकाम् प्रतिमङ्गलवारे च पूजाम् कृत्वा गतः शिवः प्रथमे पूजिता देवी शिवेन सर्वमङ्गला द्वितीये पूजिता सा च मङ्गलेन ग्रहेण च तृतीये पूजिता भद्रा मङ्गलेण नृपेण च चतुर्थे मङ्गले वारे प्रपूजिता पञ्चमे मङ्गलाकाङ्क्षी नर्मैर्मङ्गलचण्डिका पूजिता श्रुतिविश्वेशा विश्वेशः पूजिता सदा ततः सर्वत्र सम्पूज्य सा बभूवासुरेश्वरी देवादिभिश्च मुनिर्भिर्मनुभिर्मानवैर्मुने देव्याश्च मङ्गलस्तोत्रम् यः शृणोति समाहितः तन्मङ्गलम् भवेच्चश्वन्न भवेत्तदमङ्गलम् वर्धन्ते तत्पुत्रपौत्रा मङ्गलम् च दिने दिने इति श्रीब्रह्मवैवर्ते महापुराणे प्रकृतिखण्डे नारदनारायणसंवादे चतुश्चत्वारिंशोऽध्याये मङ्गलचण्डिकास्तोत्रम्